ॐ श्री मतंगी महाविद्यायै नमः। आज आप दिव्य मतंगी महाविद्या कवच श्रवण करने वाले हैं, जो कि एक शक्तिशाली कवच माना जाता है। हमारे जीवन में तरह तरह के भय होते हैं, नकारात्मक शक्तियों का भय, प्रेत का भय, तंत्र का भय और खासकर शत्रुओं का भय। इस कवच के पाठन करने से, जापन करने से, श्रवण करने से समस्त प्रकार के शत्रुओं का शमन होता है, नकारात्मक ऊर्जाओं से मुक्ति मिलती है। माँ मतंगी का यह कवच नित्य प्रतिदिन पाठन करते रहने से विद्या और बुद्धि की प्राप्ति होती है, बल की प्राप्ति होती है, धन सौभाग्य की प्राप्ति होती है, समस्त प्रकार की ग्रह बाधाओं से मुक्ति मिलती है। चलिए माता मतंगी का दिव्य कवच श्रवण करते हैं और प्रार्थना करते हैं कि हमारे जीवन से समस्त प्रकार की नकारात्मक ऊर्जा, भूत प्रेत, तंत्र, रोग बाधा और शत्रु का भय समाप्त हो जाए। सुनते रहिए दिव्य मतंगी महाविद्या का कवच, जो कि हमने लगातार श्रवण करने के लिए उपलब्ध कराया है। ॐ मातंगी महाविद्या ध्यानं श्यामां शुभ्रां सुभालां त्रिनयन कमला रत्नसिंहासनस्था भक्ताभीष्ट प्रदात्रीं सुरनिकरा कराशिव्य कञ्जाङ्गियुग्यां नीलाम्भोजांस कान्तिनिश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वरकमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी मा वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया हृदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरावदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम उरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदा नवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्गै फट् स्वाहा। ॐ मातङ्गी महाविद्या ध्यानं श्यामां शुभ्रां सुभालां त्रिनयन कमला रत्नसिंहासनस्था भक्ताभीष्टप्रदात्रीं सुरनिकरा करासेव्य कञ्जाङ्गियुग्यां नीलाम्भोजांसकान्तिनिश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वरकमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी मा वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरावदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदा नवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरावदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम उरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदा नवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरावदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम उरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदा नवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरावदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम उरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे प्रदीपाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्गै फट् स्वाहा। ॐ मातङ्गी महाविद्या ध्यानं श्यामां शुभ्रां सुभालां त्रिनयनकमला रत्नसिंहासनस्था भक्ताभीष्टप्रदात्रीं सुरनिकरा करासेव्य कञ्जाङ्गियुग्यां नीलाम्भोजांसकान्तिनिश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वरकमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी मा वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हूं मातङ्गै फट् स्वाहा। ॐ मातङ्गी महाविद्या ध्यानं श्यामां शुभ्रां सुभालां त्रिनयन कमला रत्न सिंहासनस्था भक्ताभीष्ट प्रदात्रीं सुरनिकरा कराशेभ्य कञ्जाङ्गी योग्यां नीलाम्भोजांस कान्ति निश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वर कमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी मा वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्गै फट् स्वाहा। ॐ मातङ्गी महाविद्या ध्यानं श्यामां शुभ्रां सुभालां त्रिनयन कमला रत्न सिंहासनस्था भक्ताभीष्ट प्रदात्रीं सुरनिकरा कराशेभ्य कञ्जाङ्गी योग्यां नीलाम्भोजांस कान्ति निश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वर कमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच। शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्गै फट् स्वाहा। ॐ मातङ्गी महाविद्या ध्यानं श्यामां शुभ्रां शुभालां त्रिनयन कमला रत्नसिंहासनस्था भक्ताभीष्टप्रदात्रीं सुरनिकरा कराशेभ्य कञ्जाङ्गियुग्यां नीलां भोजांसकान्तिनिश्चरनिकारारण्यदावाग्निरूपा पाशं खड्गं चतुर्भिर्वरकमलकरै खेटकाञ्चां कुसञ्चा मातङ्गी मा वहन्तीमभिमत फलदां मोदनीं चिन्तयामि। श्रीमातङ्गी देव्यै नमः। मातङ्गनी कवच। शिरो मातङ्गनी पातु भुवनेशी तु। चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुरा पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवित् परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्ग्यै हुं फट् स्वाहा। ॐ शिरो मातङ्गनी पातु भुवनेशी तु चक्षुषी तोतला कर्णयुगलं त्रिपुरा वदनं मम पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुराः पार्श्वयो पातु गुह्ये कामेश्वरी मम ऊरुद्वये तथा चण्डी जङ्घायाञ्चरति प्रिया महामाया पदे पाया सर्वाङ्गेषु कुलेश्वरी यैदं धारये नित्यं जायते सर्वदानवि परमैश्वर्यमतुलं प्राप्नोति नात्र संशयः। ॐ ह्रीं क्लीं हुं मातङ्गै फट् स्वाहा।